मेथे सरस्वती पूजिताभ्यर्थितांसि निगते त्वं प्रसीदेश नारायण नमोऽस्तुते सर्वेशे सर्वशक्तसमन्विते हेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तुते तत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते अशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते तेजांसि स्वनेनावूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानि वा सर्वशापङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजायै लोकानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताः ह्याश्रयतां प्रजान्ति